जगद्गुरुश्री आविशङ्कराचार्यविरचित आञ्जनेय भुजङ्गप्रयातस्तोत्रम् प्रसन्नाङ्गरागम् प्रवाकाञ्चनाङ्गम् जगद्बीतशौर्यम् तुषारात्रिधैर्यम् तृणीभूतहेतिम् रनोद्यद्विभूतिम् भजे वायुपुत्रं पवित्रापमित्रम् भजे पावनं भावनानित्यवासं भजे बालभानुप्रभाचारुभासं भजे चन्द्रिकाकुन्दमन्दारहासं भजे संकतं रामपूपालदासम् भजे लक्ष्मणप्राणदक्षातिदक्षं भजेतोषितानेक जीर्वाणपक्षं भजे घोरसङ्ग्रामसीमाक्षं भजे, भजे रामनामाति सम्प्रान्तम् कृताभिलनादक्षितक्षिप्तपालम् घनक्रान्तपुङ्गम् कटिस्थो वियद्वाप्तकेशं वियद्वाप्तकेशम् भुजाश्लेषिताश्वम् जयश्रीसमेतम् भजे रामदूतम् चलद्वालधातम् ब्रह्मश्चक्रवालम् खोराट्टहासं प्रविन्ना प्रजाण्डम् महासिंहनादाद्विशीर्ण भजे चाञ्जनेयं प्रभुं वज्रकायम् रविभीषण मेघनादे सनादे सरोषे समारोपणामित्रमुख्ये घनानां सुराणां समन्तं नटन्तं समन्तम् वारिदं घनद्रत्नजंहारितं कनद्दं कनदन्तविद्धूतकालोऽग्रदन्तम् पदाघातभीताधिभूताविवासम् रणक्षोनिदक्षम् भजे पिङ्गलाक्षम् महाग्राहपीडाम् महोत्पातपीडाम् महारोगपीडाम् महातीव्रपीडाम् हरत्यस्तु ते पादपद्मानुरक्तौ नमस्ते कपि श्रेष्ठ जराभारतो भूरिपीडाम् शरीरे निराधारनारूढकाडप्रतापि भवत्पादभक्तिम् भवद्भक्तिरक्तिम् पुरुश्रीहनुमत्प्रभूमे दयालु महायो विनो वा न जानन्ति तत्त्वम् निजम् राघवस्य कथं ज्ञायते माद्षे नित्यमेव प्रसीदप्रभो वा नरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहायतुल्यम् नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामत्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यम् नमस्ते सदा वायुपुत्राय तुभ्यम् नमस्ते सदा तुभ्यं नमस्ते सदा रामभक्तायतुभ्यम् हलो मद्भुजङ्गप्रयातम् प्रभाते ततोषेऽपि वाचा धरात्रेऽपि मत्यः पठन्नश्नतोऽपि प्रमुक्तो गयालो सदा सर्वदा रामभक्तिं प्रयाति इति श्रीमदाङ्गुजङ्ग प्रयातस्तु